नमस्ते महोदय। हरि ओम, नमस्ते। नमस्ते महोदय। हरि ओम, नमस्ते। आरम्भं कुर्मः वा? आम् आम् महोदय।
वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वसूर्यप्रभवो वंशः वचाल्पविषया मतिः तितीर्षुर्दुस्तरं मोहादुडुपेनास्मि सागरम् मन्दः कवियशः प्रार्थी गमिष्याम्युपहास्यताम् प्रांशुलभ्ये फले लोभादुद्बाहुरिव वामनः अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः सोऽहमाजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम् यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम् रघूणामन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामि कापि वा वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन्महीक्षितामाद्यः प्रणवश्छन्दसामिव तदन्वये शुद्धिमति प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव इति। द्रष्टुं शक्नुवन्ति खलु। इदानीं सप्तमः श्लोकः अस्ति। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। एतावत्पर्यन्तं प्रथमश्लोके कालिदासः यथा ग्रन्थकाराणां सम्प्रदायो भवति तथा नमस्काररूपं मङ्गलं कृतवान्। शब्दार्थस्वरूपयोः पार्वती परमेश्वरयोः। एवमेव द्वितीयश्लोके वसूर्यप्रभवो वंशः इत्यनेन अस्य महतः सूर्यवंशस्य वर्णने मम कियत् सामर्थ्यं वर्तते इति आत्मसामर्थ्यं चिन्तितवान्। अनन्तरं
तथैव तृतीयश्लोकेऽपि स्वकीयस्य सामर्थ्यस्य विषये एव कविसामर्थ्यविषये सः उक्तवान्। मन्दः कविशः प्रार्थी इत्यादिना। कदाचित् उन्नतस्य रघुवंशस्य वर्णने यदि अहं प्रवृत्तः भविष्यामि तर्हि उन्नतवृक्षे विद्यमानं फलं वामनः प्राप्तुं यदा प्रयतते तदा तस्य स्थितिः कीदृशी भवति तथैव ममापि स्थितिः अस्ति इति। तर्हि एतादृशस्य महतः कार्यस्य प्रवृत्तौ कुतः भवतः इच्छा इति कश्चन प्रश्नः भवति चेत् तस्य समाधानमपि सः वदति। वस्तुतः सूर्यवंशः महान् वर्तते, तथापि अस्य वंशस्य विषये रामायणादिषु पुराणादिषु सूर्यवंशस्य वर्णनम् आदावेव कृतं वर्तते। अतः तदाधारेण स्वकीयशैल्या रघुवंशस्य वर्णने महान् क्लेशः न भवति। अतः मम अस्मिन् कर्मणि सूत्रस्येवास्ति मे गतिः इति वदति। मणौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः। अतः मम अस्मिन् ग्रन्थविषये प्रवृत्तिः अथवा सञ्चारः सुकरः एव इति। एवं प्रस्तावनाम् उक्त्वा अनन्तरं रघुवंशस्य राज्ञां ये सामान्यगुणाः सर्वेषु राजसु सर्वेषु भूपतिषु विद्यमानाः परिचायकाः ये सामान्यगुणाः वर्तन्ते तान् आदौ प्रतिपादयति। कस्यचित् कुलस्य कस्यचित् वंशस्य परिचायकाः केचन गुणाः भवन्ति, केचन स्वभावाः भवन्ति। तद्वत् रघुवंशराजानामपि केचन गुणाः आसन्। तान् गुणान् सः सङ्कलय्य अवगत्य आदौ प्रतिपाद्यविषयस्य प्रतिपादनात् पूर्वं तेषां स्वभावान् कैश्चित् श्लोकैः कथयति। तत्र सोऽहमाजन्मशुद्धानाम् इत्यारभ्य रघूणाम् अन्वयं वक्ष्ये इति 9मश्लोकपर्यन्तं 5मश्लोकादारभ्य रघुवंशस्य राज्ञां सामान्यगुणाः वर्णिताः। सोऽहं पूर्वोक्तः अहं कालिदासः आजन्मशुद्धानाम् आफलोदयकर्मणाम् एवं रूपेण एतादृश विशिष्टगुणयुक्तानां राज्ञां रघूणां नाम रघुकुले उत्पन्नानां राज्ञाम् अन्वयं वक्ष्ये, तेषां कुलं कथयिष्येति, कुलविषये कथयिष्यामि इति प्रतिपादयति। तथैव अग्रे तेषां स्वभावान् श्लोकाभ्यां द्वाभ्यां यथाविधि हुताग्नीनाम् इत्यनेनापि पुनः पूर्वमेव सोऽहमाजन्म इति श्लोकेनापि एवं श्लोकद्वयेन एतावता रघुकुलराजानां सामान्यस्वभावान् कथितवान्। एवमेव अग्रेपि तेषां सामान्यगुणान् कथयति। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम् इति। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम् इति एवं रूपेण सः कालिदासः
राज्ञां सामान्यगुणान् अनुवर्तयति। त्यागाय, त्यागशब्दः अकारान्तपुल्लिङ्गः, चतुर्थी विभक्तौ एकवचने वर्तते। एवमेव संभृतार्थानां, संभृतार्थ इति अकारान्तपुल्लिङ्गः षष्ठी विभक्तौ बहुवचने अस्ति। सत्याय, सत्य इति अकारान्तनपुंसकः चतुर्थी विभक्तौ एकवचने अस्ति। मितभाषिणां, मितभाषिन् इति नकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तौ बहुवचने मितभाषिणां। गुणी गुणिनौ गुणिनः इतिवत् गुणिनाम् इति यथा भवति तथैव बहुवचने। यशसे, यशस् इति सकारान्तनपुंसकः यशः यशसी यशांसि, यशसे इति चतुर्थी विभक्तौ एकवचने। विजिगीषूणां, विजिगीषु इति उकारान्तपुल्लिङ्गशब्दः गुरुशब्दवत् चलति। विजिगीषूणाम् इति षष्ठी बहुवचने भवति। प्रजायै, प्रजा इति आकारान्तस्त्रीलिङ्गशब्दः चतुर्थी विभक्तौ एकवचने अस्ति। गृहमेधिनाम् इत्यपि गृहमेधिन् नकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तौ बहुवचने वर्तते। संभृतार्थानाम् इत्यत्र बहुव्रीहि समासः अस्ति। संभृतः अर्थः यैः ते संभृतार्थाः तेषां संभृतार्थानां। संभृतः इत्युक्ते संगृहीतः, अर्थः इत्युक्ते ऐश्वर्यं, यैः ऐश्वर्यं संगृहीतं तेषां राज्ञां वंशं कथयिष्ये इत्यर्थः। मितभाषिणाम् अत्र उपपदसमासः अस्ति। कृद्वृत्तिः, कृदन्तशब्दः अयं। मितं भाषितुं शीलं येषान्ते इति। मितभाषिणः तेषां, मितं नियन्त्रितम् अल्पं भाषन्ते इत्यर्थः। तेषां स्वभावः सर्वदा न्यूनं भाषन्ते, कार्यमधिकं कुर्वन्ति इत्यर्थः। अतः ये न्यूनं भाषन्ते ते कार्यमधिकं कुर्वन्ति इति अस्य आशयः। ये अधिकं भाषन्ते ते कदाचित् केवलं भाषन्ते एव, कार्यं न कुर्वन्ति। अतः अत्र तथा नास्ति। मितभाषिणाम् इत्युक्ते स्वल्पभाषकाः। किमर्थम् इति चेत् सत्याय इति अनन्तरं विश्लेषणं कुर्मः। विजिगीषूणां, विजेतुम् इच्छवः, विजिगीषवः तेषाम् इति अत्र कृदन्तशब्दः अयं। सनाशंसभिक्ष उहु इति सूत्रेण सन्नन्ताद्धातोः कर्तरि अर्थे उ इति प्रत्ययो भवति। अतः विजिगीषूणाम् इति कृदन्तशब्दः। गृहमेधिनाम् इत्यपि उपपदसमासः। गृहैः मेधितुं शीलं येषां ते। गृहैः, गृहैः इत्युक्ते दाराभिः, गृहैः। दारेष्वपि गृहाः पुंसि इत्यमरः। दारेष्वपि गृहाः पुंसि। दाराः पत्नी इत्यर्थे गृहाः इति शब्दः अस्ति। गृहाः, दाराः इति पत्नी इत्यर्थः। दाराः इति बहुवचने अस्ति इति कृत्वा बहुपत्न्यः इति न अर्थः। एवमेव गृहाः इति अस्ति, बहुवचने अस्ति, अतः गृहाः इति बहुपत्न्यः इत्यर्थः नास्ति, पत्न्या इत्यर्थः। पत्न्या मेधितुं, मेधितुम् इत्युक्ते सङ्गन्तुम्, उपगन्तुं, शीलं येषां ते। महोदय तत्र गृहाः इति सर्वदा बहुवचने अस्ति, परन्तु समस्तपदे पुनः एकवचने आगच्छति वा? समस्तपदे तु वचनमेव न भवति, प्रातिपदिकमेव भवति सर्वत्रापि। ओके। सुपः लुक् भवति, सुपोधातु प्रातिपदिकयोः सुपः लुक् भवति, प्रातिपदिकमेव समस्ते पदे अवशिष्यते। अतः तत्र एकवचनमपि भवितुमर्हति, द्विवचनमपि भवितुमर्हति, बहुवचनमपि भवितुमर्हति।
तत्र शब्दानुसारम् अर्थानुसारम् अस्माभिः एकवचनं वा द्विवचनं वा बहुवचनं वा स्वीकृत्य विग्रहः क्रियते। अतः एव गृहैः मेधितुम् इति उक्तं, गृहेण इति नोक्तं। यतोहि दारेष्वपि गृहाः पुंसि इति नित्यबहुवचनान्त शब्दः, गृहशब्दः दाराः इत्यर्थे, पत्नी इत्यर्थे। गृहं घर होम हाउस इत्यर्थे तु गृहम् इति नपुंसके एव। पुनः नवग्रहाः तत्र ग्रहशब्दः अस्ति, सः भिन्नः। ग्रह तत्र ग्रहशब्दः, नवग्रहाः तत्र गृहाः न, तत्र ग्रहाः, सः शब्दः भिन्नः। तदा गृहैः मेधितुं शीलं येषाम् इति उपपदसमासः कृदन्तशब्दः। एवं रूपेण अत्र वृत्तिः अस्ति। इदानीम् अन्वयः सः अहम् इति पूर्वश्लोकात् स्वीक्रियते, सोऽहमाजन्म इत्यारभ्य अत्र अनुवर्तते। अतः सः अहं त्यागाय संभृतार्थानां, यथा श्लोकः अस्ति तथैव अत्रापि अन्वयः। त्यागाय संभृतार्थानां, सत्याय मितभाषिणां, यशसे विजिगीषूणां, प्रजायै गृहमेधिनां, रघूणाम् अन्वयं वक्ष्ये इति एकवाक्यता अस्ति। नाम अन्वयः। इदानीं त्यागाय संभृतार्थानां, त्यागाय इत्युक्ते दातुं, दानार्थं, संभृतार्थानां संगृहीत ऐश्वर्याणां, संगृहीत धनानाम् इत्यर्थः। नाम दानं कर्तुमेव ये रघुवंशस्य राजानः ऐश्वर्यं संगृह्णन्ति स्म, ऐश्वर्यस्य संग्रहणं कुर्वन्ति स्म। सर्वेषामपेक्षया अहमेव धनी भवेयं, वयमेव धनिकाः भवामः इति हेतोः ते धनसंग्रहणं न कुर्वन्ति स्म। अधिकाधिकतया दानं कर्तव्यं, तर्हि ऐश्वर्यम् आवश्यकम्, ऐश्वर्यस्य संग्रहणं कर्तव्यम्। अतः अधिकाधिकतया दानं कर्तुं ते धनसंग्रहणं कुर्वन्ति स्म, न तु दुर्व्यवहारार्थं वा, न तु वयमेव धनिकाः भवामः सर्वेषामपेक्षया इति हेतोः। अतः दानार्थं ये ऐश्वर्यसंग्रहणं कुर्वन्ति स्म तेषां तादृशानां राज्ञां वंशं कथयिष्यामि इति प्रतिज्ञां करोति कालिदासः। एवमेव सत्याय मितभाषिणां, सत्याय सत्यं वक्तुं, तथ्यं वक्तुं, वास्तविकं वक्तुं, मितभाषिणां अल्पमेव ये भाषन्ते स्म, अल्पमेव भाषणस्वभावः येषाम् आसीत्, तादृशानां राज्ञां, रघुवंशस्य राज्ञां वंशं कथयिष्यामि। सत्यं वक्तुं, कदाचित् अधिकं वदामश्चेत् किमपि किमपि वा जल्पनं भवेत्, असत्यमपि तत्र अन्तर्भवितुं शक्यते। किमपि किमपि वयम् अधिकं भाषामहे, असत्यमपि तत्र अन्तर्भवितुं शक्यते। अनन्तरं तद् अस्माभिरेव उक्तम्, अस्माभिरेव कर्तुं न शक्यते इति वा भवेत्। अतः तत्र अहमेव वाग्मी अस्मि इति हेतोः वा, अन्येषां पराभवार्थं वा ते अधिकं न भाषन्ते स्म, नाम अल्पमेव भाषन्ते स्म। यतः तत्र तेषां तथा आग्रहः नासीत्, अधिकभाषणेन वयं विद्वांसः इति, पण्डिताः इति वा प्रपञ्चे परिचिनुमः इति वा तेषां मनसि नासीत्। अल्पभाषणेन सत्यस्य संरक्षणं भवति, सत्यं रक्षितं भवति, कार्यम् अधिकं करणीयमिति तेषां रघुवंशस्य राज्ञां स्वभावः आसीत्। एवमेव यशसे विजिगीषूणां, यशसे कीर्तये, विजिगीषूणां युद्धेषु जयं प्राप्तुम् इच्छन्ति स्म, कीर्तिं प्राप्तुं, न तु तत्र
सम्पत्तिसङ्ग्रहाय न तु राज्यस्य विस्ताराय अपि तु कीर्तिं प्राप्तुं। नाम रघुवंशस्य राजानः इत्युक्ते तत्र एते गुणाः तेषु सन्ति इति जनेषु तेषां कीर्तिः प्रसरेत्। कीर्त्यर्थं, कीर्तिनिमित्तं, यशोनिमित्तं ते युद्धं जेतुम् इच्छन्ति स्म, न तु धनसंग्रहाय वा अथवा राज्यविस्ताराय वा। प्यूटेनेव न कुर्वन्ति स्म। किं किं? प्यूटेन् यथा करोति तथा न। तथा नास्ति। एवमेव कीर्तिसम्पादनार्थम् इति। अतः ते हननं न कुर्वन्ति स्म, मारणं न कुर्वन्ति स्म। यदि नानुमन्यते चेदेव अथवा विरोधं करोति चेदेव, यदि ते अन्तर्भवन्ति तर्हि तेषां रक्षणमेव भवति स्म। अतः कीर्तये न तु अन्येषां पीडनाय अथवा धनसङ्ग्रहणाय इति वा। प्रजायै गृहमेधिनां, प्रजायै सन्तानार्थं प्रजातन्तुं मा विवच्छेत्सीः इति तत्र स्नातके उपदेशः क्रियते उपनिषदा। अध्ययनानन्तरं विवाहः क्रियते, विवाहः सन्तानार्थं क्रियते न तु भोगार्थम् इति। अतः प्रजायै सन्तानप्राप्त्यर्थमेव तैः रघुवंशस्य राजभिः विवाहः क्रियते स्म, न तु कामवासना निमित्तं, न तु भोगार्थम् इति तस्य आशयः। अतः ये रघुवंशस्य राजानः दानं कर्तुम् ऐश्वर्यस्य संग्रहणं कुर्वन्ति स्म, ये रघुवंशस्य राजानः सत्यस्य संरक्षणार्थम् अल्पमेव भाषन्ते स्म, ये रघुवंशस्य राजानः कीर्तिनिमित्तं विजेतुमिच्छन्ति स्म, ये रघुवंशस्य राजानः सन्तानप्राप्त्यर्थमेव पत्न्या उपगन्तुम् इच्छन्ति स्म, नाम विवाहं कुर्वन्ति स्म, तादृशानां रघुवंशस्य राज्ञां वंशस्य वर्णनम् अहं कथयिष्ये इति कालिदासः कथयति। एकवारं तात्पर्यमपि द्रष्टुं शक्नुवन्ति। अत्र त्यागाय त्यागार्थं, सत्याय सत्यार्थम् इति तादर्थ्ये चतुर्थी भवति। एवञ्च एतादृशैः चतुर्भिः गुणैः, नाम संभृतार्थाः, मितभाषिणः, विजिगीषवः, गृहमेधिनः, एवं रूपेण एतैः चतुर्भिः विशिष्टगुणैः किं ज्ञायते इत्युक्ते दानम् इत्यनेन परोपकारित्वं तेषां ज्ञायते। सत्यम् इत्यनेन तत्र सत्यस्य संरक्षणम् इति ज्ञायते। अनन्तरं यशसे विजिगीषूणाम् इत्यनेन यशः प्राधान्यं, यशोधनानां हि यशो गरीयः इत्यपि तत्र आयाति अग्रे। अतः यशः परत्वमपि अनेन ज्ञायते। प्रजायै गृहमेधिनाम् इत्यनेन तत्र पितॄणां यद्भवति, पितॄणां ऋणं यद्भवति तस्य ऋणविमोचनमपि, पितॄणां ऋणविमोचनमपि भवति इति एतैः चतुर्भिः गुणैः तत्र कालिदासः रघुवंशस्य राज्ञां वर्णनद्वारा समाजाय बोधयितुमिच्छति। अतः एतत् काव्यं, रघुवंशकाव्यम् इत्युक्ते केवलं तत्र रघुवंशस्य राज्ञां वर्णनमिति न, तत्तु सर्वेषां कृते नाम नीतिमपि बोधयति। नाम इदानीम् अस्माभिः धनसङ्ग्रहणं किमर्थं कर्तव्यम् इत्युक्ते दानं कर्तुं, परन्तु अद्यत्वे वयं पश्यामः सङ्ग्रहणमेव क्रियते, पुत्रस्य पौत्रस्य प्रपौत्रस्य पुनः एवम् अग्रे 7-10 सन्तानपर्यन्तमपि यथा धनस्य संरक्षणं भवेत् तथा स्विस् बैंक इत्यादिषु स्थापयन्ति।
अतः तथा नास्ति, दानम् अधिकं करणीयम् इति समाजाय बोधयितुम् इच्छति। अतः रघुवंशस्य राज्ञः एवम् आसन्, राजानः एवम् आसन् इति वर्णनद्वारा तत्र समाजाय एवं बोधयति। अतः सत्यायमितभाषणामित्यनेन सर्वैः अल्पमेव भाषणीयं, कार्यं कर्तव्यम् इति। परन्तु वयं पश्यामः, वक्तारः बहु वदन्ति समाजे, परन्तु स्वयं नाचरन्ति। तर्हि कथं ते आदर्शभूताः भवन्ति? अतः अल्पं भाषन्ते चेत् यद् अस्माभिः उक्तं तावत् अस्माभिरपि कर्तुं शक्यते। अधिकं वदामः तर्हि असत्यमेव अधिकं भवितुमर्हति। तथा करणीयम्, एवम् आचरणीयं, स्वयमेव नाचरति, तर्हि अन्येषां कृते उपदिशति चेत् कथं भवति? तर्हि तत्र एकं सुभाषितमपि अस्ति, परोपदेशसमये जनाः सर्वेपि पण्डिताः, स्वस्यानुष्ठानसमये मुनयोऽप्यपण्डिताः इति तद्वत् न भवेत्। अतः अल्पमेव भाषणीयम्, अधिकं न भाषणीयम् इत्यपि सः बोधयति। यतोहि तत्र कदाचित् असत्यमेव अधिकं भवितुमर्हति इति भयम्। पुनः यशः, कीर्तिः इति प्रधानभूता। किमर्थमिति चेत् पश्यन्तु, वयम् इदानीं रामायणस्य कथाम् इदानीमपि शृणुमः। कदारभ्य रामायणं, रामः कदा आसीत्? तत्र युगद्वयं जातम्। इदानीं वयं तृतीये युगे, नाम त्रेतायुगतः द्वापरायुगम् उत्तीर्य इदानीं वयं कलियुगे स्मः। कलियुगेपि कति वर्षाणि जातानि, तथापि वयं रामस्य कीर्तिं, तत्र आगतानां राज्ञां कीर्तिं वर्णयामः। यत् किमर्थमिति चेत् तेषां यशः एव प्रधानमासीत्। अत एव तेषां स्वभावस्य, तेषां चरित्रस्य, तेषाम् इतिहासस्य वर्णनम् अद्यापि वयं कुर्मः। अतः यशः प्रधानत्वमपि भवेज्जनानामिति सः बोधयितुम् इच्छति। एवमेव प्रजायै गृहमेधिनां, तेषां राज्ञां वर्णनद्वारा समाजाय एवं बोधयितुम् इच्छति। विवाहः इत्युक्ते कामवासनापूर्णाय नास्ति, अपि तु प्रजातन्तुं मा विवच्छेत्सीः इति या उपनिषत्, तैत्तरीयोपनिषत् बोधयति, तद्वत् शास्त्रानुसारं सन्तानप्राप्त्यर्थमेव विवाहः कर्तव्यः इति नियमानुसारम् इति तत्र शास्त्रमपि बोधयितुं, शास्त्रमपि जनानां कृते बोधयितुं एवं रूपेण 4 विशेषणानि राज्ञाम् आसन् इति उक्त्वा समाजं प्रति कालिदासः एवं बोधयितुम् इच्छति इति तात्पर्यम्। महोदय, एक प्रश्नः अत्र मिद् धातोः तत्र मेधा इति पदस्य प्रयोगः विद्वत्ता इत्यर्थे भवति। अत्र तु भिन्न अर्थः अस्ति। तत्र समानधातुः वा अथवा अन्यधातुः अस्ति? अत्र मेधृसङ्गमे इति, मेधृसङ्गमे इति धातुः निनि प्रत्ययः, नाम सङ्गमनम्, उपगमनम् इत्यर्थः। पत्न्या सह उपगमनं, पत्नीम् उपगच्छति इत्यर्थः। किमर्थं? सन्तानार्थम् इति। अतः मेधा इति शब्दः अत्र नास्ति, मेधृसङ्गमे। मेधा इति पदं नास्ति। मम प्रश्नः आसीत् तत्र धातु समानधातुः वा भिन्नधातुः इति। मेधा इति शब्दः अस्ति, कृदन्तशब्दः, तस्य अत्रापि मेधितुम् अस्ति। तयोः धातुः समानधातुः वा अथवा भिन्नधातुः वा इति मम प्रश्नः। धातुः समानः भवितुमर्हति, परन्तु धातूनाम् अनेकार्थत्वात् तत्र कः अर्थः स्वीकृतः इति द्रष्टव्यं। वदिष्यामि। मेधा इति वदिष्यामि। एवमेव समानः एव धातुः, मेधृसङ्गमे इति। मेधते सङ्गच्छते अस्यां, मेधा सत्यम्। अस्तु महोदय। सङ्गच्छते अर्थः समानः, परन्तु सन्दर्भानुसारं तत्र सङ्गमनं भिन्नम्, अत्र सङ्गमनं भिन्नं, तावदेव।
बुद्धिविषये अवगतम् धातुः समानः अर्थः अपि समानः तत्र सन्दर्भानुसारम् उपगमनं सङ्गमनम् इति भिन्नं तावदेव एवं समानः धातुः अग्रे शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम् अनेन श्लोकेन तत्र व्यवस्थाम् अवस्थया व्यवस्थां वर्णयति नाम मनुष्याणां याः चतस्रः अवस्थाः भवन्ति ताः अवस्थाः अनेन श्लोकेन व्यवस्थापयति शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते तनुत्यजाम् इति शैशवे शैशव इति अकारान्त नपुंसकलिंग शब्दः सप्तम एकवचनम् अभ्यस्तविद्यानां रघूणाम् इति तस्यैव विशेषणमस्ति अतः अभ्यस्तविद्य इति अकारान्त पुल्लिंग शब्दः षष्ठी विभक्तौ बहुवचने अस्ति रामशब्दौ चलति यौवने इति यौवन इति अकारान्त नपुंसकलिंग शब्दः सप्तम एकवचने अस्ति विषयैषिणाम् इति विषयैषिन् इति नकारान्त पुल्लिंग शब्दः षष्ठी विभक्तौ बहुवचने अस्ति वार्धके इति वार्धक अकारान्त नपुंसकलिंग शब्दः सप्तम एकवचने अस्ति मुनिवृत्तीनाम् इत्यपि मुनिवृत्ति इकारान्त पुल्लिंग शब्दः षष्ठी विभक्तौ बहुवचने अस्ति योगेन इति योग शब्दः अकारान्त पुल्लिंगः तृतीया विभक्तौ एकवचने अस्ति अन्ते अन्त इति अकारान्त पुल्लिंग शब्दः सप्तम एकवचने अस्ति अन्तर् इति अव्ययमपि अस्ति तद्भिन्नम् अन्ते इति अन्तः लास्ट इत्यर्थे अन्तः सिद्धान्तः इत्यादिषु यः अन्तशब्दः अस्ति स एव सिद्धः अन्तः एण्ड् नाम निष्कर्षः कन्क्लूजन् इति तत्र अतः अन्तः इत्युक्ते लास्ट तनुत्यजाम् तनुत्यज इति जकारान्त पुल्लिंग शब्दः षष्ठी विभक्तौ बहुवचने अस्ति तनुत्यग तनुत्यग तनुत्यजौ तनुत्यजः तनुत्यजः तनुत्यजोः तनुत्यजाम् इति षष्ठी बहुवचने भवति एवं रूपेण शब्दपरिचयः इदानीं शैशवे शिशोः भावः शैशवम् इति तत्र प्राणभृज्जातिवयोवचनोद्गात्रादिभ्योऽन् इति शिशोः भावः शैशवम् शिशुत्वं शैशवं बाल्यम् इति अमरः शैशवम् इत्युक्ते बाल्यम् इत्यर्थः अतः अत्र भावार्थे अन्य प्रत्ययः अस्ति शिशोः भावः शैशवम् इति अभ्यस्तविद्या शैशवमिति तद्धितान्त शब्दः अभ्यस्तविद्यानाम् अभ्यस्ताः विद्याः यैः ते अभ्यस्ताः विद्याः यैः ते अभ्यस्तविद्याः इति अकारान्त पुल्लिङ्गः भवति बहुव्रीहि समासकारणेन बहुवचने नाम यैः बाल्यकाले सर्वाः विद्याः पठिताः चतुर्दश विद्याः इति वयं वदामः वेदांगादि विद्याः याः सन्ति चतुर्दश विद्याः इति वदामः सकलाः विद्याः ये रघुवंशस्य राजानः अभ्यस्तवन्तः पठितवन्तः ते इत्यर्थः एवमेव यौवने शैशवानन्तरं यौवनम् इति स्वीकृतम् यूनां भावः यौवनं यूनां भावः यौवनं यूनां कर्म यौवनम् इति वा भावकर्मणो यूनां भावः यौवनम् इत्यत्र अण् प्रत्ययः भवति भावार्थे हायनान्तयुवादिभ्योऽण् इति सूत्रेण यूनां भावः अथवा कर्म इत्यर्थे
अण् प्रत्ययः तद्धितान्तः अयं शब्दः विषयैषिणाम् इति उपपदसमासः कृद्वृत्तिः विषयान् एष्टुं शीलं येषां ते इत्यर्थः विषयान् एष्टुं शीलं येषां ते विषयाः इत्युक्ते सृक्चन्दनवनितादिविषयाः लौकिकविषयाः भोगविषयाः इत्यर्थः तान् प्राप्तुं येषाम् इच्छा वर्तते तादृशाः तादृशाः कदा यौवने यौवने विषयेषिणामिति तस्याम् अवस्थायां यौवनावस्थायां सृक्चन्दनवनितादि भोगविषयान् इच्छन्ति स्म इति पुनः तृतीया अवस्था वार्धकं वृद्धस्य भावः वार्धकं वार्धकं वृद्धसंघाते वृद्धत्वे वृद्धकर्मणि इति विश्वकोशः तत्र द्वन्द्वमनोज्ञादिभ्यश्च इति सूत्रेण मनोज्ञादिगणे अयं शब्दः अस्ति अतः वृद्धशब्दात् वुञ् प्रत्यये युगोरनाकौ इति अनादेशे आदिवृद्धौ अकादेशे वार्धक इति शब्दः भवति वार्धकं नाम वृद्धावस्थायाम् इत्यर्थः वृद्धस्य भावः वार्धकं वार्धके इति अयमपि शब्दः तद्धितान्तशब्दः द्वन्द्वमनोज्ञादिभ्यश्च इति सूत्रेण वुञ् प्रत्ययेन सिद्ध्यति पुनः मुनिवृत्तीनाम् इत्युक्ते वानप्रस्थावस्थायां मुनयः महर्षयः यथा आचरन्ति तथा एते वृद्धावस्थायाम् आचरन्ति स्म वानप्रस्थावस्था इत्युक्ते वृद्धावस्थायामेव भवति अतः वृद्धावस्थायां ते राजानः किं कुर्वन्ति स्म इति चेत् मुनीनां वृत्तिरिव वृत्तिः येषां ते मुनिवृत्तयः तेषां मुनिवृत्तीनाम् इति बहुव्रीहि समासः सप्तम्युपमानपूर्वपदस्योत्तरवदलोपश्च इति एकं वार्तिकमस्ति तेन वार्तिकेन अत्र समासो भवति यथा गजाननः इत्यादिषु गजस्य आननमिव आननं यस्य सः गजाननः तद्वत् अत्रापि मुनीनां वृत्तिरिव वृत्तिः येषां ते मुनीनां वृत्तिः मुनीनां नाम वानप्रस्थावस्थायां महर्षीणां या वृत्तिः यः व्यवहारो भवति सः व्यवहारः येषाम् इदानीं वर्तते तादृशाः राजानः इत्यर्थः तेषां वर्णनं करिष्यामि इति अनन्तरम् अन्ते योगेन तनुत्यजाम् इति अस्ति तनुत्यजाम् तनुं त्यजन्ति इति तनुत्यजः तनुम् इत्युक्ते शरीरं तनुं त्यजन्ति इति तनुत्यजः इत्यर्थः अयमपि उपपदसमासः तनुत्यक् क्विबन्तशब्दः तनुं त्यजन्ति इति तनुत्यक् इति भवति बहुवचने तनुत्यजः पर्णध्वत् इत्यादिवत् तनुत्यज तनुं शरीरं त्यजन्ति इति तनुत्यजः उपपदसमासः कृदन्तशब्दः इदानीम् अन्वयं पश्यामः शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते अथवा अन्ते योगेन तनुत्यजां रघूणाम् अन्वयं वक्ष्ये अहं कालिदासः शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनाम् अन्ते योगेन तनुत्यजां रघूणाम् अन्वयं वक्ष्ये इति सुलभं सः अहं पूर्वोक्तः अहं कालिदासः शैशवे अभ्यस्तविद्यानां नाम बाल्यकाले पठित सर्वविद्यानां सर्वविधम् अभ्यासं कृतवताम् इत्यर्थः विद्याभ्यासं कृतवतां यौवने विषयेषिणां तारुण्ये यौवने विषयेषिणां नाम भोगाभिलाषिणां वार्धके मुनिवृत्तीनां वृद्धावस्थायां मुनीनां व्यवहारं कुर्वताम् अन्ते नाम मरणकाले
योगेन चित्तवृत्तिनिरोधेन नाम ध्यानेन तनुत्यजां देहत्यागं कुर्वतां रघूणाम् अन्वयं वक्ष्ये इत्यनेन किं बोधयितुमिच्छति कालिदासः इत्युक्ते एषा या व्यवस्था मानवजीवनस्य परिकल्पिता तस्याः परिपालनं ते राजानः सम्यक्तया कुर्वन्ति स्म। यस्मिन् काले यदाचरणीयं तदेव कुर्वन्ति स्म। इदानीं किं भवति, शैशवे इदानीं फास्ट फुड तद्वत् इदानीं फास्ट व्यवहारः। अतः शैशवे यत् करणीयं नाम यौवने यत् करणीयं तदेव इदानीं शैशवे आरभन्ते जनाः। तर्हि एतत् सर्वं व्यवस्था विरुद्धम्। अतः कालिदासः किं बोधयितुमिच्छति इत्युक्ते यस्याम् अवस्थायां यत् करणीयं तदेव ते कुर्वन्ति स्म इत्यनेन समाजस्य कृते एतत् बोधयितुमिच्छति जनैरपि एवमेव आचरणीयम्। किम् आचरणीयं, शैशवावस्थायां नाम कुमारावस्थायां भवतु यौवनपर्यन्तं विशिष्य अध्ययनविषये अवधानं दातव्यम्। शैशवे अभ्यस्तविद्यानां अत एव आदौ उपनयनादिसंस्काराः क्रियन्ते स्म। तदनन्तरं तत्र वेदाभ्यासः अथवा शास्त्राध्ययनं भवति स्म पुरा। अतः शैशवावस्थायां सर्वविद्याः ते पठन्ति स्म इत्यनेन तस्याम् अवस्थायां केवलं पठनमेव इति बोधयति। अनन्तरं सर्वदा आमरणम् अध्ययनमेव इति नास्ति। पुनः द्वितीयावस्थायां पुनः विवाहादिकं क्रियते। तन्निमित्तम् एतादृश विषयाणाम् इच्छा भवति, सृक्चन्दनवनितादिविषयाणाम् इच्छा भवति। तेन पुनः यौवनावस्था परिपाल्यते। अतः यौवने तारुण्यावस्थायां ते राजानः विषयान् इच्छन्ति स्म इत्युक्ते भोगविषयान्, भोगाभिलाषिणः ते भवन्ति स्म इति। तादृश अभिलाषः कियत्पर्यन्तम् इति चेत् वृद्धावस्थापर्यन्तं। वार्धके मुनिवृत्तीनां पुनः वृद्धावस्थायां ते किं कुर्वन्ति स्म इति चेत् मुनीनां यः व्यवहारो भवति, या वृत्तिर्भवति तां वृत्तिं ते परिपालयन्ति स्म। नाम वृद्धावस्थायां सर्वविधराज्यं सर्वविधभोगं परित्यज्य ते वानप्रस्थाश्रमं स्वीकुर्वन्ति स्म। तत्र कंदमूलादिकं खादित्वा केवलं वेदान्तविषये चिन्तयन्ति स्म इति तात्पर्यम्। नाम वानप्रस्थावस्था इत्युक्ते तत्र अरण्ये उषित्वा राज्यभोगादिकं त्यक्त्वा केवलं तत्र काषायादि वस्त्रेण कंदमूलादिकमेव खादित्वा विशेष अभिलाषादिकं त्यक्त्वा जीवनं यापयन्ति। तद्वत् एते राजानः वानप्रस्थाश्रमं परिपालयन्ति स्म इति आशयः। ततः वृद्धावस्थायाम् एतादृश अभिलाषाः न भवेयुः। यतोहि तदा किञ्चित् अग्रिमयात्रा निमित्तम् आलोचनीयं भवति। तन्निमित्तं इतोपि पुण्यं सम्पादनीयम्। अतः तस्याम् अवस्थायां एतादृश अध्यात्मचिन्तनं करणीयम् इति बोधयति। तेन किं भवति, योगेन अन्ते तनुत्यजाम्। अन्ते नाम मरणकाले ते योगेन तनुत्यजां नाम योगेन तनुत्यजः भवन्ति स्म। उपविश्येव मरणं नाम ध्यानावस्थायामेव ते निलीनाः भवन्ति स्म। तादृशानां नाम एतत् सुखमरणम् इति उच्यते। अतः योगेन ध्यानेन चित्तवृत्तिनिरोधेनैव ते इह शरीरत्यागं कुर्वन्ति स्म। तादृशानां राज्ञां वंशस्य वर्णनम् अहं करिष्यामि इति कालिदासः कथयति। अनेन प्रत्येकम् अवस्थायां यत् कर्म शास्त्रेण बोध्यते तदेव कर्म समाजेन कर्तव्यं, जनैः कर्तव्यम् इति कालिदासः बोधयति। अत एव प्रथमे वयसि नाधीतं द्वितीये नार्जितं धनं
तृतीये न तपस्तप्तं चतुर्थे किं करिष्यति इति एकं वाक्यमस्ति, एकः श्लोकः अस्ति। प्रथमे वयसि न अधीतं, द्वितीये न अर्जितं धनं, तृतीये न तपः तप्तं, चतुर्थे किं करिष्यति इति प्रश्नः भवति। अतः प्रथमे वयसि किं कर्तव्यं नाम शैशवावस्थायां किं कर्तव्यम् इत्युक्ते अध्ययनं कर्तव्यं। पुनः यौवनावस्थायां किं कर्तव्यं तदा तु उद्योगावसरः, ततः नार्जितं धनं तदा धनम् अर्जनीयं। तृतीयावस्था वानप्रस्थावस्था तपस्यावस्था, तृतीये न तपस्तप्तं तर्हि चतुर्थे किं करिष्यति, मरणकाले सुखमरणं न भवति, अतः चतुर्थे किं करिष्यति इति एकः श्लोकः अस्ति एतादृशसन्दर्भे। अतः चतस्रः अवस्थाः, चत्वारः वर्णाः, चत्वारः आश्रमाः, एवं रूपेण अस्माकं सनातन संप्रदाये व्यवस्था वर्तते। अतः तदाधारेण समाजेन भाव्यम् इति आशयमपि बोधयितुकामः कालिदासः राज्ञां वर्णनव्याजेन समाजाय एतादृशान् अमूल्यांशान् अपि बोधयति। अयं मुख्यः विषयः अस्माभिः चिन्तनीयः। अवगतं खलु? आम्। द्वितीये नार्जितं धनं, प्रथमे नार्जिता विद्या इति, तृतीये नार्जिता कीर्तिः, तृतीये न तपस्तप्तं, चतुर्थे किं करिष्यति इति। अस्तु, कोऽपि प्रश्नः अस्ति? अस्ति। अतः एतत् सर्वेषां कृते, प्राप्तजन्मवतां मनुष्याणां सर्वेषां कृते एते विषयाः कालिदासेन राज्ञां वर्णनानुषङ्गेण बोध्यन्ते इति तात्पर्यम्। अतः शैशवे अभ्यासं कृतवतां, यौवने भोगाभिलाषिणां, वृद्धावस्थायां मुनिव्यवहारवतां, मरणकाले योगेन ध्यानेन शरीरं त्यक्तुं सिद्धानाम् अथवा शरीरं त्यक्तुं योग्यानां राज्ञां वंशं कथयिष्यामि इति तात्पर्यं भवति। अग्रे रघूणामन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। रघूणाम् अन्वयं वक्ष्ये तनुवाग्विभवोऽपि विभवः अपि सन् तद्गुणैः कर्णम् आगत्य चापलाय प्रचोदितः। इदानीम् अत्र क्रियापदं वदति। सोऽहमाजन्मशुद्धानाम् इत्यारभ्य पंचमे श्लोके रघूणाम् अन्वयं वक्ष्ये इत्यत्र वक्ष्ये इति क्रियापदं कथयति। अतः एतावत्पर्यन्तं क्रियापदं नासीत्, केवलं षष्ठ्यामेव आसीत्, अभ्यस्तविद्यानां विशेषणाम् एवं रूपेण। अत्र तादृशानां रघूणाम् इत्युक्ते रघुकुले उत्पन्नानां राज्ञां नाम रघुवंशीयानां राज्ञाम् अन्वयं वक्ष्ये। अन्वयः इत्युक्ते वंशः, तं वंशं कथयिष्यामि इति। तत्र पूर्वमेव आगतम्, अन्वयः इत्युक्ते वंशः इति।
अस्तु इदानीं रघूणाम् इति रघु इति उकारान्त पुल्लिङ्गशब्दः षष्ठी बहुवचने अस्ति। अन्वयम् इति अन्वय इति अकारान्त पुल्लिङ्गशब्दः द्वितीयैकवचने वर्तते। वक्ष्ये इति ब्रून् व्यक्तायां वाचि इति धातुः। ब्रून् व्यक्तायां वाचि उभयपदी वर्तते। ब्रून् व्यक्तायां वाचि इति उभयपदी। तत्र ब्रूते इति आत्मनेपदी यः भवति तस्य लृट् लकारे उत्तमपुरुषस्य एकवचने भवति वक्ष्ये इति। वक्ष्यते, वक्ष्येते, वक्ष्यन्ते, वक्ष्यसे, वक्ष्येथे, वक्ष्यध्वे, वक्ष्ये, वक्ष्यावहे, वक्ष्यामहे इति तत्र लृट् लकारे उत्तमपुरुषे एकवचने भवति। तनुवाग् विभवः इति अकारान्त पुल्लिङ्गशब्दः प्रथमैकवचनम्। अपि इति अव्ययम्। सन् इति सत् इति तकारान्त शब्दः अस्ति पुल्लिङ्गे। सन् सन्तौ सन्तः, सन्तं सन्तौ सतः एव रूपेण चलति। सन् इति प्रथमैकवचने वर्तते। एवमेव तद्गुणैः इति तद्गुण इति अकारान्त पुल्लिङ्गशब्दः तृतीया विभक्तौ बहुवचने वर्तते। कर्णमागत्य, कर्णम् आगत्य, कर्णमिति कर्ण इति अकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्तौ एकवचने अस्ति। आगत्य इति आङ् उपसर्गः गम् धातुः ल्यप् आदेशः नाम ल्यबन्तम् अव्ययमस्ति। चापलाय इति चापल इति अकारान्त नपुंसकः चतुर्थैकवचने वर्तते। चपलस्य इदम् इति चापलम्। चपलस्य इदं कर्म इति चापलम्। तत्र चापलाय प्रचोदितः हायनान्त युवादिभ्यो नित्यनेनैव युवादिगणे अयं शब्दः अस्ति। अतः चपलस्य कर्म, चपलस्य भावः इति वा चापलशब्दः तद्धितान्तः भवति। प्रचोदितः इति प्र उपसर्गः चुदिर्प्रेरणे इति धातुः प्रचोदयति इति चुरादिगणे अस्ति। तप्रत्ययान्तः। अतः अयं कृदन्तः शब्दः भवति अकारान्त पुल्लिङ्गः। एवञ्च शब्दपरिचयः जातः। इदानीं तनुवाग् विभवः इत्यत्र समासः अस्ति। वाचां विभवः, विभवः इत्युक्ते प्रसारः इत्यर्थः। वाचां विभवः वाग्विभवः। तनुः, तनुः वाग्विभवः यस्य सः। तनुः इत्युक्ते स्वल्पः इत्यर्थः। स्वल्पः, तनुशब्दः स्वल्पार्थेपि विद्यते। अतः स्वल्पः, लघुः, स्वल्पः, अल्पः वाग्विभवः, वाचां प्रसारः यस्य सः। यस्य कालिदासस्य वाग् प्रसारः स्वल्पः तथापि इति। एवं समासः। तद्गुणैः, तेषां गुणैः, तेषां गुणाः तद्गुणाः तैः। तेषाम् इत्युक्ते रघुकुले उत्पन्नानां राज्ञां गुणैः, विशिष्टगुणैः इत्यर्थः। अन्वयः सः अहं कालिदासः तनुवाग् विभवः अपि तद्गुणैः कर्णम् आगत्य चापलाय प्रचोदितः सन् रघूणाम् अन्वयं वक्ष्ये इति। सः अहं, तादृशः अहं
पूर्वोक्तः अहं कालिदासः तनुवाग्विभवः वाण्याः अल्पं सामर्थ्यम् अस्ति चेदपि तद्गुणैः रघुवंशस्य राज्ञां विशिष्टैः गुणैः स्वभावैः कर्णं श्रोत्रम् आगत्य प्राप्य चापलाय चाञ्चल्याय नाम चपलम् इत्युक्ते किम् चञ्चलं चञ्चलस्वभावः इति वदामः चपलः इत्युक्ते चञ्चलः इति वदामः चञ्चलः इत्यस्य कः अर्थः किमपि सः झटिति करोति चञ्चलः सः अनिष्टं वा इष्टं वा इति तत्र करणीयम् अकरणीयम् इत्यत्र तत्र तस्य यस्य निर्णयः नास्ति सः किमपि करणीयं वा झटिति करोति अकरणीयं वा झटिति करोति तत्र किं करणीयं किम् अकरणीयम् इति सः न जानाति तादृशः भवति तत्र नाम झटिति यः अविमृश्य करोति अविमृश्य करणरूपं चापलम् इति व्याख्याने लिखितम् अतः चपलकर्म इत्युक्ते यः अविचार्य झटिति करोति किमपि तादृशं कर्म तदेव भवति चापलम् अतः चापलाय इत्युक्ते अविचार्य कर्तुम् इत्यर्थः अविचार्य इत्युक्ते तत्र झटिति तत् कार्यं कर्तव्यमेव इति तदेव चापलं कर्म भवति तत् कर्तुं नाम अविमृश्य कर्म कर्तुं प्रचोदितः प्रेरितः सन् प्रेरितः भवन् अहं कालिदासः रघूणाम् अन्वयं वक्ष्ये रघुकुले उत्पन्नानां राज्ञाम् अन्वयं वंशं कथयिष्ये इति तात्पर्यम् यद्यपि मम वाण्याः सामर्थ्यम् अल्पमस्ति यतोहि पूर्वमेव उक्तवान् सूर्यप्रभवः वंशः महान् विद्यते अतः मम वाण्याः सामर्थ्यम् अल्पमेव तथापि रघुवंशस्य राज्ञां वंशस्य वर्णने तत्परः किमर्थं तत्परः इत्युक्ते तेषां ये गुणाः सन्ति स्वभावाः ते अत्यन्तं बोधनीयाः सन्ति समाजाय ते अत्यन्तं वक्तव्याः सन्ति तेषां प्रचारः प्रसारः करणीयः अस्ति अतः यतोहि यदा कालिदासः रामायणादिकं पठितवान् वयं न जानीमः तस्य आशयेन वयं ज्ञातुं शक्नुमः तद्गुणैः इति कथयति तद्गुणान् सः कथं ज्ञातवान् इत्युक्ते वाल्मीकिरामायणादिकं पठित्वैव भवितुमर्हति अतः तादृश मूलकाव्यादीनि पठित्वा नाम यत्र रघुवंशस्य राज्ञां नाम सूर्यवंशस्य राज्ञां वर्णनमस्ति तादृश वर्णनं पठित्वैव ज्ञात्वैव तद्गुणैः इति वक्तुं शक्नोति अतः रघुवंशस्य राज्ञां गुणैः कर्णमागत्य नाम तेषां गुणान् श्रुत्वा सः अत्यन्तं प्रेरितः अरे अवश्यम् एतत् कर्म कर्तव्यमेव एतेषां विषये मया वक्तव्यमेव इति वयं चिन्तयामः खलु येषां गुणाः उत्तमाः भवन्ति येषां स्वभावाः उत्तमाः भवन्ति यैः कार्यम् अत्युत्तमं कृतं वर्तते तादृशानां विषये वक्तुम् अस्माकमपि उत्साहः भवति वयमपि तेषां प्रचारं प्रसारादिकं कुर्मः तद्वदेव कालिदासः अपि वस्तुतः वाल्मीकि रामायणादिषु रघुवंशस्य वर्णनं कृतमस्ति तथापि स्वशैल्या समाजाय तेषां गुणान् बोधयितुं सः रघुवंशस्य लेखने प्रवृत्तः रघुवंशस्य ग्रन्थने प्रवृत्तः कारणम् एतदेव तेषां विशिष्टाः यथा आजन्मशुद्धादि गुणाः पूर्वमुक्ताः तादृशगुणैः कर्णमागत्य सः प्रेरितो भवति नाम ते गुणाः एव एतं कालिदासं प्रेरितवन्तः भवान् अवश्यं नाम एतादृशं प्रचाररूपं कर्म करोतु इति तथा प्रेरितः अभवत् सः तेषां गुणैः अतः तद्गुणैः कर्णमागत्य नाम तादृशगुणान् सः श्रुत्वा
रघुवंशस्य राज्ञाम् अथवा सूर्यवंशस्य राज्ञां गुणान् श्रुत्वा चापलाय प्रचोदितः। चापलाय इत्युक्ते अविमृश्य नाम झटिति तत्कर्म करणीयं, न विचारणीयं, पुनः विमर्शः करणीयं न करणीयः, करणीयं वा न करणीयं वा इति न, करणीयमेव इति चापलाय अविमृश्य कर्म कर्तुं प्रचोदितः सन् सः कालिदासः रघूणाम् अन्वयं वक्ष्ये इति प्रतिज्ञां कृतवान्। अहम् अवश्यं रघुवंशस्य राज्ञां वंशस्य वर्णनं करिष्यामि इति। अतः तादृशस्य महतः वंशस्य वर्णने वाण्याः नाम वर्णनार्थं शब्दाः अपेक्षिताः। तादृशानां शब्दानाम् अल्पत्वमस्ति चेदपि, तस्य वाक् प्रसारः अल्पः अस्ति चेदपि, तेषां गुणैः प्रेरितः सन् सः इदानीम् अवश्यं मया रघुवंशं लेखनीयम् इति मत्वा रघूणामन्वयं वक्ष्ये इति इदानीं प्रतिज्ञातं कथयति। अवश्यं रघूणां वंशं कथयिष्यामि इति। एतावता तस्य प्रतिज्ञा समाप्ता। नाम रघुवंशस्य राज्ञां ये विशिष्टाः सामान्यगुणाः नाम वंशपरिचायकाः ये गुणाः सन्ति तान् श्रुत्वा सः अवश्यं प्रेरितः इदानीं रघुवंशस्य वर्णनं कर्तुम् उद्युक्तः अभवत् इति तात्पर्यम्। अवगतं वा? आम्। अग्रे तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामिकापि वा। तं सन्तः श्रोतुम् अर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते हि अग्नौ विशुद्धिः श्यामिका अपि वा। अत्र अर्थान्तरन्यासालङ्कारः अस्ति अस्मिन् श्लोके। अग्रे पुनः उपमालङ्काराः आरभ्यन्ते। विशिष्य तम् इति तद् शब्दः दकारान्त पुल्लिङ्गः सर्वनाम शब्दः, सः तौ ते तम् इति द्वितीया विभक्तौ एकवचने, सन्तः इति पूर्वमागतमेव सन् इति सन् सन्तौ सन्तः इति तकारान्त पुल्लिङ्ग शब्दः प्रथमा बहुवचने, श्रोतुम् इति तुमुन्नन्तम् अव्ययम्, अर्हन्ति इति अर्ह पूजायाम् इति भ्वादि गणीयः धातुः, अर्हति अर्हतः अर्हन्ति इति प्रथमपुरुष बहुवचने अस्ति। सदसद्व्यक्तिहेतवः, सदसद्व्यक्तिहेतु इति उकारान्त पुल्लिङ्ग शब्दः प्रथमा विभक्तौ बहुवचने अस्ति। हेम्नः इति हेमन् इति नकारान्त नपुंसकलिङ्ग शब्दः, हेम हेमनि हेमानि हेम्नः इति षष्ठी विभक्तौ एकवचने अस्ति। संलक्ष्यते इति सम् उपसर्गः लक्ष्यदर्शने धातुः लक्ष्यते इति भवति। अत्र कर्मणि लक्ष्यते लक्ष्यते संलक्ष्यते संलक्ष्येते संलक्ष्यन्ते संलक्ष्यसे संलक्ष्येथे संलक्ष्यध्वे संलक्ष्ये संलक्ष्यावहे संलक्ष्यामहे इति कर्मणि लट्लकारे प्रथमपुरुषे एकवचने भवति। हि इति अव्ययम्, अग्नौ इति अग्नि इति इकारान्त पुल्लिङ्गः सप्तमे एकवचने भवति। विशुद्धिः इति इकारान्त स्त्रीलिङ्गः प्रथमे एकवचने भवति। श्यामिका इत्यपि आकारान्त स्त्रीलिङ्गः प्रथमे एकवचने भवति। अपि एवं वा इति द्वयम् अव्ययम्। सदसद्व्यक्तिहेतवः इत्यत्र समासः अस्ति। सत् च असत् च सदसति, सत् च असत् च सदसति, सदसतोः व्यक्तिः इत्युक्ते अभिव्यक्तिः इत्यर्थः। सदसतोः व्यक्तिः सदसद्व्यक्तिः, सदसद्व्यक्तेः हेतवः, सदसद्व्यक्तिहेतवः इति तत्र षष्ठी तत्पुरुषसमासः अस्ति। श्यामिका इत्यत्र अज्ञाता श्यामा श्यामिका इति स्वार्थे एकं प्रत्ययः भवति स्त्रीलिङ्गे श्यामिका इति। इदानीम् अन्वयः सदसद्व्यक्तिहेतवः सन्तः तं श्रोतुम् अर्हन्ति हि
हेम्नः विशुद्धिः अपि वा श्यामिका अग्नौ संलक्ष्यते इति। सदसद्व्यक्तिहेतवः सन्तः सत् किम् असत् किम्, योग्यं किम् अयोग्यं किम्, उत्तमः कः अनुत्तमः कः, एवं रूपेण सत् असत् ज्ञातुम् अथवा अभिव्यञ्जयितुं ये समर्थाः तादृशाः इत्यर्थः। सदसद्व्यक्तिहेतवः सत्यस्य असत्यस्य च विवेचनं कर्तुं ये समर्थाः तादृशाः सन्तः सज्जनाः तं तम् इति अत्र नागतं तं ग्रन्थं तं रघुवंशनामकं ग्रन्थं श्रोतुं श्रवणं कर्तुम् आकर्णयितुम् अर्हन्ति योग्याः भवन्ति। नाम कोऽपि वा अस्य रघुवंशस्य सत्वम् असत्वं सत्यम् असत्यं च प्रतिपादयितुं न शक्नोति। रघुवंशं समीचीनमस्ति वा न वा, योग्यं वा न वा इति रघुवंशस्य परीक्षणार्थं रघुवंशस्य वास्तविकतायाः निर्णयार्थं के समर्थाः इति चेत् येषां विवेकज्ञानमस्ति, सदसद्व्यक्तिहेतवः, ये पंडिताः, ये विद्वांसः वस्तुतः, तादृशाः सज्जनाः एव एतं प्रबन्धम् एतं ग्रन्थं श्रोतुमर्हन्ति, नाम पठितुमर्हन्ति वा ज्ञातुमर्हन्ति वा इति वक्तुं शक्नुमः। किमर्थमिति चेत् हेम्नः विशुद्धिः सुवर्णस्य काञ्चनस्य विशुद्धिः, विशुद्धिः इत्युक्ते ओरिजिनल विशुद्धिः, निर्दुष्टं स्वरूपम्, अथवा अपि वा इत्युक्ते अथवा श्यामिका इत्युक्ते दुष्टं स्वरूपं, मिश्रण स्वरूपं, तत्र डुप्लिकेट कुत्र ज्ञायते, अग्नौ संलक्ष्यते, वह्नौ ज्ञायते, वह्नौ दृश्यते, वह्नौ अस्माभिः परीक्ष्यते, परीक्षितुं शक्यते। स्वर्णस्य नाम स्वर्णम् ओरिजिनल अस्ति वा डुप्लिकेट अस्ति वा। इदानीं वयम् आपणं गच्छामः, इदानीं तु स्वर्णसदृशाः आपणाः भवन्ति, नाम आपणे स्वर्णसदृशानि आभरणानि भवन्ति। वयं साक्षात् पश्यामश्चेत् एवं चकास्ति, प्रकाशते, वयं चिन्तयामः एतत् अवश्यं स्वर्णमेव। किञ्चित् कानिचन दिनानि यदि धरामः, धारणं कुर्मः, यदि नष्टं चेत् तर्हि एतत् स्वर्णं न भवति। अतः तादृशस्य स्वर्णस्य परीक्षणं कुत्र क्रियते, अग्नौ क्रियते। स्वर्णस्य विशुद्धिः श्यामिका, विशुद्धिः इत्युक्ते ओरिजिनालिटी, नाम तद् वास्तविकं वा न वा। श्यामिका इत्युक्ते तस्य काला, श्यामिका इत्युक्ते तत् दुष्टं स्वरूपम् इत्यर्थः, तस्य मिश्रणस्वरूपं। स्वर्णे किमपि मिश्रीकृत्य यच्छन्ति चेत् झटिति नष्टं भवति। अतः तादृश सुवर्णस्य वास्तविकं स्वरूपं दुष्टं स्वरूपं च यथा अस्माभिः अग्नौ परीक्ष्यते, तद्वत् एतस्य ग्रन्थस्य परीक्षणे के समर्थाः इत्युक्ते सज्जनाः। नाम सज्जनेषु अस्य ग्रन्थस्य परीक्षणं योग्यम् इति तात्पर्यम्। यथा स्वर्णस्य परीक्षणम् अग्नौ योग्यं, तद्वत् एतस्य ग्रन्थस्य परीक्षणं सज्जनेषु योग्यं। नाम सज्जनाः एतस्य ग्रन्थस्य परीक्षणं कर्तुं योग्याः, यथा अग्निः सुवर्णस्य परीक्षणं कर्तुं योग्यः भवति इति। अत्र विशिष्टा उक्तिः काचित् भवति, सामान्या उक्तिः काचित् भवति। अतः अर्थान्तरन्यासालङ्कारः भवति। उक्तिरर्थान्तरन्यासः स्यात् सामान्यविशेषयोः इति लक्षणमस्ति। एका सामान्या उक्तिः, एका विशिष्टा उक्तिः। हेम्नः विशुद्धिः, हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिः श्यामिकापि वा इति सामान्या उक्तिः सर्वत्र भवति, सर्वेषु विषयेषु, एतादृशविषयेषु। अतः
सा सामान्य उक्तिर्भवति। विशिष्टा उक्तिः का इत्युक्ते अस्मिन् सन्दर्भे सज्जनाः एव एतं ग्रन्थं पठितुमर्हन्ति इति विशेषः। अतः सामान्य विशेषोक्तिद्वयं यत्र भवति तत्र अर्थान्तरन्यासालङ्कारः भवति। अतः उक्तिरर्थान्तरन्यासः स्यात् सामान्यविशेषयोः इति तत्र कुवलयानन्दे लक्षणम् आयाति। एवञ्च सज्जनाः एतं ग्रन्थं पठितुम् अर्हन्ति। तत् सज्जनाः इत्युक्ते येषां सदसद्विवेकबुद्धिः वर्तते। सज्जनाः इत्युक्ते सज्जनाः भवन्ति समाजे, परन्तु विवेकज्ञानं न भवति। तद् योग्यं वा न वा इति निर्णेतुं न शक्नुवन्ति। अतः एतद् विशेषणमस्ति, सदसद्व्यक्तिहेतवः सन्तः इति। अतः तादृशाः सज्जनाः एव एतं रघुवंशनामकं ग्रन्थं श्रोतुम् अर्हन्ति। अन्येषां तु तत्र विवेकज्ञानं न भवति। कदाचित् किञ्चित् पठित्वा अरे कालिदासेन एवं किमर्थं लिखितम्, एतद् अयोग्यम्, एतत् सर्वथा दुष्टमस्ति, कालिदासः अनुत्तमः उत्तमः नास्ति, एवं रूपेण झटिति निर्णयः न स्वीकर्तव्यः इति सः किञ्चित् बोधयति इति भाति। अतः विवेकज्ञानम् आवश्यकम् इति अनेन श्लोकेन बोधयति। अवगतम्? अद्य सर्वे शान्ताः वा शान्ताः वा? न महोदय, अत्र काचित् स्वप्रशंसा अपि भासते खलु अस्मिन् श्लोके। पूर्वं तु बहु तत्र विनीतः आसन्, इदानीम् अस्मिन् श्लोके इदानीं कठोरः भवति खलु। इदानीं स्ट्रिक्ट् कुर्वन् अस्ति सः, आर्डर् स्ट्रिक्ट् कुर्वन् अस्ति इदानीं। कोऽपि मम ग्रन्थं पठितुं न शक्नोति इति। अस्माभिः तु अग्रे न पठनीयमेव, वयं तु सन्तः न सन्ति। सन्तः भवेयुः इति आशयः तस्य। नाम सदसद् विवेकता सम्पादनीया इति। इदानीं तस्यैव अभावः खलु प्रपञ्चे वयं पश्यामः। विवेकज्ञानं नास्ति, विवेकज्ञानादेव समाजस्य हानिः जायते। किं सत्यं किम् असत्यम् इति निर्णेतुम् असमर्थाः एव जायन्ते। अतः तादृशं सामर्थ्यम् आगन्तव्यं, तदा एव योग्यता आयाति इति बोधयति। तस्य आशयः एवमेव। नाम तत्र कठोरता नाम अन्या काचित् कठोरता नास्ति, तत्र विवेकज्ञानं सम्पादनीयं येन अस्य ग्रन्थस्य पठने अधिकारः भवति। अत्र ग्रन्थे अनुबन्धचतुष्टयं भवति खलु, विषयः, प्रयोजनं, पुनः अधिकारी, सम्बन्धः इति विषयचतुष्टयं भवति। तद्वत् अत्रापि अधिकारी कः इति वदति अनेन। एतं ग्रन्थं पठितुम् अधिकारी अपि भवेत्। इदानीम् अहं बालकः अस्मि, महाभाष्यं पठामि इति चेत् भवति वा? क्रमेण गन्तव्यं, तत्र अधिकारत्वं सम्पादनीयं ग्रन्थस्य पठने। अतः न्यायादिशास्त्रेषु लक्षणमपि उच्यते। न्यायग्रन्थस्य पठने कः अधिकारी इत्युक्ते यस्य व्याकरणज्ञानमस्ति, अनधीत न्यायशास्त्रः, अधीत पदशास्त्रः, सः एव भवति अधिकारी। व्याकरणज्ञानं स्यात् परन्तु न्यायज्ञानं न स्यात्, तादृश एव न्यायज्ञानस्य पठने अधिकारी भवति इति तत्र उच्यते। तद्वत् अस्य ग्रन्थस्यापि पठने कः अधिकारी इत्युक्ते यस्य विवेकज्ञानमस्ति, सदसद्व्यक्तिः यस्य वर्तते, तादृशः एव एतं ग्रन्थं श्रोतुमर्हति इत्यस्य इदमेव तात्पर्यं। कः अधिकारी भवति ग्रन्थस्य पठने इति तत्र अनुबन्धचतुष्टये यः अधिकारी इति वर्तते तं प्रतिपादयति। पूर्वं रघूणामन्वयं वक्ष्ये इत्यनेन तत्र विषयः उक्तः। नाम एतादृश रघूणां वंशं कथयिष्यामि इति विषयः उक्तः। इदानीम् अधिकारी उक्तः। पुनः तत्र सम्बन्धस्तु प्रतिपाद्यप्रतिपादकभावसम्बन्धः। प्रयोजनं तु उच्यते एव सर्वत्र। इदानीं ग्रन्थे सम्पूर्णतया उच्यते। पुनः आदितः आरभ्य तत्र वागर्थप्रतिपत्तये इत्यादिना शब्दार्थज्ञानाय तत्र प्रयोजनम् उक्तं। पुनः पशूर्यप्रभुवंशः इत्याद्यारभ्य
अस्य वंशस्य विषये किमर्थं ज्ञातव्यम् अथवा अस्य ग्रन्थस्य पठनं किमर्थं कर्तव्यम् इत्यादिकं साक्षात् तत्र नोक्तं चेदपि अस्माभिः अवगन्तव्यं, तस्य आशयः अवगन्तव्यः, ग्रन्थस्य किं प्रयोजनं, ग्रन्थस्य पठने कः अधिकारी, तत्र कः सम्बन्धः वर्तते, किं प्रयोजनमस्ति, कः अधिकारी वर्तते, एवं रूपेण अनुबन्धचतुष्टयं तत्र प्रतिपादितं वर्तते अप्रत्यक्षतया। नाम साक्षात् इदं प्रयोजनमिति नोक्तं, कुत्रचित् ग्रन्थेषु प्रयोजनम् उच्यते, इदं प्रयोजनम् अयम् अधिकारी एवं रूपेण साक्षात् पङ्क्त्या उच्यते, परन्तु कालिदासेन तथा पङ्क्त्या नोक्तं, परन्तु श्लोकेन सः भावः उक्तः वर्तते। अवगतं वा? आं महोदय। तर्हि अग्रिमं पठामः। इदानीं प्रतिपाद्यं विषयं प्रस्तौति ग्रन्थे। ग्रन्थे तेन इदानीं कथम् आरम्भः क्रियते इति चेत् इदानीं वर्ण्यं वस्तु प्रतिपादयति। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन्महीक्षितामाद्यः प्रणवश्छन्दसामिव। वैवस्वतः मनुः नाम माननीयः मनीषिणाम् आसीत् महीक्षिताम् आद्यः प्रणवः छन्दसाम् इव। वैवस्वतः इति अकारान्त पुल्लिङ्गशब्दः, मनुः उकारान्त पुल्लिङ्गशब्दः, नामन् नकारान्त नपुंसकशब्दः, नाम नामनी नामानि इति, माननीयः इति अकारान्त पुल्लिङ्गशब्दः, मनीषिणाम् इति मनीषिन् इति नकारान्त पुल्लिङ्गः, धीरो मनीषी ज्ञः प्राज्ञः संख्यावान् पंडितः कविः। मनीषी ज्ञः प्राज्ञः एवं रूपेण अमरः अस्ति, ततः प्राज्ञः बुद्धिमान् इति। आसीत् असभुवि धातुः लङ् लकारे आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसम् आस्व आस्म एवं रूपेण लङ् लकारे प्रथमपुरुषे एकवचने चलति। महीक्षिताम्, महीक्षित् इति तकारान्त पुल्लिङ्गशब्दः षष्ठी बहुवचने वर्तते। महीक्षित्, महीक्षितौ, महीक्षितः, महीक्षितः, महीक्षितोः, महीक्षिताम् इति बहुवचने। अयमपि शब्दः वृत्तिविषये अनन्तरं वदामि। आद्यः अकारान्त पुल्लिङ्गशब्दः प्रथमाविभक्तौ एकवचने, प्रणवः इत्यपि अकारान्त पुल्लिङ्गशब्दः प्रथमाविभक्तौ एकवचने, छन्दसाम् इति छन्दस् सकारान्त नपुंसकलिङ्गशब्दः षष्ठी बहुवचने, छन्दः छन्दसि छन्दांसि, छन्दसः छन्दसोः छन्दसाम् इति षष्ठी बहुवचने। छन्दः इति वृत्तम् इत्यर्थेपि अस्ति, छन्दः इति वेदः इत्यर्थेपि वर्तते। इव इति अव्ययम्, छन्दसाम् इति बहुवचने चत्वारः वेदाः सन्ति अतः। वैवस्वतः इति विवस्वतः अपत्यं पुमान् वैवस्वतः तद्धितान्तशब्दः। विवस्वान् सूर्यः, तस्य अपत्यं पुमान् इति वैवस्वतः मनुः। मानवः इति वयं वदामः, मनुः इति आद्यः राजा आसीत् नाम आद्यः पुरुषः इति। मनीषिणां, मनीषा येषाम् अस्ति, बुद्धिर्मनीषाधिषणा धीः प्रज्ञा शेमुषी मतिः इति अमरः। अतः मनीषा इति बुद्धिः, येषां बुद्धिरस्ति ते मनीषिणः, येषां मनीषा वर्तते ते मनीषिणः, बुद्धिमन्तः इत्यर्थः। महीक्षितामिति महीं क्षियन्ति, क्षियन्ति इति वस्तुतः क्षये इति वर्तते, परन्तु अत्र पालनार्थे स्वीकृतः धातूनाम् अनेकार्थत्वात्, अतः महीं पालयन्ति इत्यर्थे तत्र महीक्षितः इति उपपदसमासः क्विप् प्रत्ययान्तः शब्दः, अयं कृदन्तशब्दः। एवं रूपेण वृत्तिरस्ति। अन्वयः मनीषिणां माननीयः वैवस्वतः नाम मनुः, छन्दसां प्रणवः इव महीक्षिताम् आद्यः आसीत्। अत्र उपमालङ्कारः विद्यते।
मनीषिणां विदुषां माननीयः पूजनीयः वैवस्वतः नाम सूर्यपुत्रः वैवस्वत इति नामकः मनुः प्रथमः मनुः छन्दसां प्रणवः इव छन्दसां ऋग्वेद यजुर्वेद सामवेद अथर्ववेद वेदानां प्रणवः ओंकारः इव यथा महीक्षितां भूपतीनां आद्यः प्रथमः आसीत् अभवत्। विदुषां पंडितानां पूजनीयः पंडितजनाः अपि पूजयन्ति स्म। तादृशानां विदुषां पूजनीयः वैवस्वतः वैवस्वत इति वैवस्वतमन्वन्तरे इति संकल्पे वदन्ति। वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः शुभदक्षिणतीरे एवं रूपेण तत्र अग्रे अग्रे वदन्ति प्रदेशानुसारम्। अतः वैवस्वतः इति ततः आरभ्यते अस्माकं तत्र परंपरा संप्रदाय। अतः वैवस्वतः नाम मनुः महीक्षिताम् आद्यः आसीत्। महीक्षिताम् इत्युक्ते तत्र भूपतीनाम् आद्यः भूरक्षकेषु पृथिवीरक्षकेषु प्रथमः रक्षकः आसीत्। यथा वेदानां मूलं किम् इत्युक्ते प्रणवः। अकार उकार मकार इति नारायणोपनिषदि आगच्छति। ओम इत्यत्र वर्णत्रयमस्ति। अकार उकार मकार इति अ उ गुणे कृते ओ इति भवति। अनन्तरं मकारः अस्ति। अतः ओम ऋग्वेद यजुर्वेद सामवेदाः अथर्वणवेदस्तु अनन्तरम् आगतः। इति वेदास्त्रयस्त्रयी इति अमरकोशः अस्ति। अतः त्रयी इति वेदस्य अपरं नाम अस्ति। चतुर्थः वेदः अथर्वणाङ्गिरसः इति अस्ति। अंगिरो महर्षिणा अनन्तरम् अथर्ववेदः दृष्टः। त्रिषु वेदेषु ये अवशिष्टाः विषयाः प्रत्यक्षतया अबोधिताः विषयाः आसन् तान् विषयान् तत्र आयुर्वेद पशु पक्षिशास्त्रादि विषयान् अवगत्य अवशिष्टान् इति अवगत्य सः अनन्तरम् अथर्ववेदं प्रत्यपादयत्। कः अथर्वणाङ्गिरसः इति अंगिराः इति एकः महर्षिः सः अथर्ववेदं दृष्टवान् इति परंपरायां श्रूयते। अतः व्यासे विव्यासवेदान् इति व्यासः त्रीन् वेदान् व्यभजत् ऋग्वेद यजुर्वेद सामवेद रूपेण। अनन्तरम् अंगिरा महर्षिः अथर्ववेदं दृष्टवान् इति संप्रदाये अस्ति। अतः तत्र छन्दसां वेदानां यथा मूलं प्रणवः नाम ओम इति ज्योतिः। ओम इत्यत्र किम् अस्ति इति वयं ज्ञातुं न शक्नुमः एव। अस्मादृशानां सुतरां बुद्धिर्नास्ति। महर्षिभिरेव कष्टम् अनुभूतम्। ओम इत्यत्र सर्वम् अस्ति। ओम इत्यत्र सर्व प्रपञ्चः अस्ति। ओम इत्यत्र ओम इति ज्योतिः। परन्तु ओम इत्यनेन ओम इति केवलम् अकारः ओम इति वर्णः इति वयं चिन्तयामः। परन्तु तत्रैव सर्वं निहितमस्ति। तत्सर्थ ओम इति केवलं ओमित्येकाक्षरं ब्रह्म इति अस्ति उपनिषदि। ओमित्येकाक्षरं ब्रह्म तत्र किं ब्रह्म अस्ति एतत् सर्वं ज्ञातुं क्रमेण तत्र व्यासेन त्रयः वेदाः विभक्ताः। ऋग्वेदः यजुर्वेदः सामवेदः एवं रूपेण। पुनः तस्य अनन्ताः शाखाः एकैकस्य वेदस्य यथा ऋग्वेदस्य 1विंशतिधा बाहुरिच्यं 9धाथर्वणवेदः सहस्रवर्त्मा सामवेदः 100मध्वर्युशाखाः एवं रूपेण महाभाष्ये अस्ति। अतः एकैकस्य वेदस्य अनन्ताः एवं रूपेण शाखाः सन्ति। परन्तु अद्यत्वे तत्सर्वं लुप्तमस्ति। सः अपरः विषयः। एवमेव पुनः वेदाङ्गानि 6 वेदाङ्गानि तत्रापि पुनः व्याकरणमिति तत्र एकः वेदाङ्गः एकं वेदाङ्गं। तत्र पुनः ऐन्द्रचन्द्र कृत्स्नकाश एवं रूपेण पुनः नैकानि व्याकरणानि। शिक्षाः शताधिकशिक्षाः सन्ति। पाणिनीयशिक्षा याज्ञवल्क्यशिक्षा एवं रूपेण। अतः प्रत्येकं विषयस्यापि विस्तारः अभवत्।
प्रत्येकं ग्रन्थस्यापि विस्तारः अभवत्, प्रचारः अभवत्, प्रसारः अभवत्। अतः ओम् इत्यारभ्य एवम्। अतः मूलं किम् इत्युक्ते ओम् इति। यथा वेदानां प्रणवः मूलं, प्रणवः आद्यः, ओङ्कारः आद्यः, तथा भूपतीनाम् आद्यः मनुः इति तात्पर्यम्। तावदेव, किमपि नास्ति। अत्र उपमालङ्कारः विद्यते। यथा छन्दसां प्रणवः आद्यः तथा भूपतीनाम् आद्यः मनुः। अतः मनुः इति प्रणवसदृशः, महीक्षितः इति छन्दस्सदृशाः। एवं रूपेण तत्र उपमालङ्कारः विद्यते। आद्यत्वम् इति सामान्यधर्मः, प्रणवः अपि आद्यः, अत्र मनुः अपि आद्यः। अतः आद्यत्वम् इति उभयत्रापि सामान्यधर्मः इति कृत्वा उपमालङ्कारः अत्र अस्ति। इव इति अस्त्येव, छन्दसामिव इति, अतः उपमालङ्कारः विद्यते। अवगतं? कोऽपि प्रश्नः अस्ति? अवगतम्। अवगतम्। तदन्वये शुद्धिमति प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव। तदन्वये शुद्धिमति प्रसूतः शुद्धिमत्तरः दिलीपः इति राजेन्दुः इन्दुः क्षीरनिधौ इव, क्षीरनिधाविव एचोयवायावः इति यान्तवान्तादेशसन्धिः अस्ति। तदन्वये, तदन्वय इति अकारान्त पुल्लिङ्गशब्दः सप्तमी एकवचने। शुद्धिमति, शुद्धिमान्, शुद्धिमन्तौ, शुद्धिमन्तः इति शुद्धिमत् अकारान्त पुल्लिङ्गः सप्तमी एकवचने अस्ति। प्रसूतः इति अकारान्त पुल्लिङ्गः प्रथमे एकवचने अस्ति। शुद्धिमत्तरः इत्यपि अकारान्त पुल्लिङ्गः प्रथमे एकवचने अस्ति। दिलीपः इत्यपि अकारान्त पुल्लिङ्गः प्रथमे एकवचने अस्ति। इति अव्ययं राजेन्दुः इत्यपि उकारान्त पुल्लिङ्गः प्रथमे एकवचने अस्ति। इन्दुः इत्यपि उकारान्त पुल्लिङ्गः प्रथमे एकवचने अस्ति। क्षीरनिधौ, क्षीरनिधि इति इकारान्त पुल्लिङ्गः सप्तमी एकवचने अस्ति। इव इति अव्ययं जानन्त्येव। तदन्वये इत्यत्र समासः अस्ति। तेषाम् अन्वयः, तदन्वय, अन्वयः इति वंशः, अन्ववायोन्वयो वंशो गोत्रं चाभिजनङ्कुलम् इति अमरकोशः अस्ति, हलायुधः अस्ति। हलायुधकोशानुसारम् अन्वयः इति वंशः, अमरकोशेऽपि अस्ति। तेषाम् अन्वयः तदन्वयः इति षष्ठी तत्पुरुषसमासः। तस्य अन्वयः इति उच्यतां, तेषाम् इति बहुवचनं नावश्यकं, यतोहि वैवस्वतः नाम मनुः इति आद्यं प्रथमम् उक्तवान्। अतः तस्य अन्वये नाम तस्य वंशे, वैवस्वत वंशे अथवा सूर्यवंशे एवं वक्तुं शक्यते। मनोः वंशे इति वक्तुम्, आद्यः मनुः इति उक्तम्, अतः मनुवंशे इति स्वीकुर्मः। अतः तस्य इति तस्य अन्वयः तदन्वयः इति षष्ठी तत्पुरुषसमासः। शुद्धिमति इति शुद्धिः अस्य अस्ति इति शुद्धिमान्, तदस्यास्त्यस्मिन् इति मतुः, मतु प्रत्ययान्तः शब्दः अयं तद्धितान्त शब्दः। शुद्धिमत्तरः इत्यपि तद्धितान्त शब्दः। शुद्धिः अस्य अस्ति इति शुद्धिमान्, अयं शुद्धिमान्, अयं शुद्धिमान् इति शुद्धिमत्तरः नाम अतिशयेन शुद्धिमान् इति शुद्धिमत्तरः। अतिशयेन शुद्धिमान्, शुद्धिमत्तरः, अतिपवित्रः इत्यर्थः। राजेन्दुः, राजा इंदुरिव, राजा इंदुरिव राजेन्दुः इति उपमानोत्तर क्रमधारय, कर्मधारय समासः। राजा इंदुरिव इति राजेन्दुः कर्मधारय समासः। क्षीरनिधौ, क्षीरस्य निधिः, क्षीरनिधिः इति षष्ठी तत्पुरुषसमासः। एवं रूपेण वृत्तिरस्ति। इदानीम् अन्वयः एवमस्ति। शुद्धिमति तदन्वये शुद्धिमत्तरः दिलीपः इति राजेन्दुः क्षीरनिधौ इन्दुः इव प्रसूतः। चन्द्रः कुतः कुत्र प्रसूतः इत्युक्ते क्षीरसागरे, अत एव खलु सः शुभ्रः अस्ति, क्षीरसागरे उत्पन्नः। तद्वत् दिलीपः अपि उत्पन्नः कुत्र? शुद्धिमति तदन्वये,
अत्यन्तं पवित्रे तदन्वये इत्युक्ते मनोः वंशे अथवा सूर्यवंशे अथवा वैवस्वत नामक मनुवंशे शुद्धिमत्तरः अत्यन्तं पवित्रः अत्यन्तं निष्कलङ्कः दिलीपः दिलीप इति नामकः इति एवं राजेन्दुः नृपश्रेष्ठः राजश्रेष्ठः क्षीरनिधौ क्षीरसमुद्रे दुग्धसागरे इंदुः चंद्रः इव यथा प्रसूतः उत्पन्नः यथा क्षीरसमुद्रे चंद्रः उत्पन्नः तथा पवित्रे मनोः वंशे अत्यन्तं शुद्धिमान् अत्यन्तं पवित्रः दिलीपनामकः राजश्रेष्ठः उत्पन्नः इति तात्पर्यम्। क्षीरसागरे यथा प्रकाशमानः चंद्रः उत्पन्नः तथा दोषरहिते अत्यन्तं पवित्रे मनोः वंशे अत्यन्तं पवित्रः दिलीपनामकः राजश्रेष्ठः उत्पन्नः इति तात्पर्यम्। इदानीं दिलीपस्य वर्णनम् अनेन श्लोकेन आरभ्यते। इतः अग्रे दिलीपस्य वर्णनमेव वर्तते। अतः नाम वस्तुतः राजानः बहवः आसन्। यतोहि सूर्यवंशः इति महान् वंशः। अन्येषामपि राज्ञां चारित्र्यमस्ति, तेषामपि पराक्रमः प्रभावः, तेषामपि तत्र योगदानमस्ति। तथापि कविः इच्छा, कविः यस्मिन् राज्ञि यान् गुणान् पश्यति तदाधारेण सः तम् उत्थापयितुम् अथवा उत्तोलयितुम् उत्तेजयितुम् इच्छति। कवेः स्वातन्त्र्यम्। इदानीं सः यदि दिलीपस्य वर्णनं न इच्छति चेत् तस्य इच्छा, सः दिलीपस्य वर्णनम् इच्छति। अतः अन्येषां राज्ञां का गतिः इति न प्रष्टव्यम्। यतोहि सः इच्छति एतेषु राजसु एते गुणाः सन्ति, अतः अहम् इच्छामि। अतः यद्यपि रघुवंशः इति अस्ति ग्रन्थस्य नाम, तथापि सः दिलीपतः आरभते। विशिष्य रघोः पराक्रमान् अधिकतया वर्णयति, अतः रघुवंशमिति नाम दत्तवान्। नो चेत् दिलीपवंशम् इत्यपि नामकरणं तत्र कर्तुं शक्यते स्म। परन्तु अधिकतया रघोः पराक्रमान् वर्णयति इति कृत्वा तत्र रघोः वर्णनम् अधिकतया विधाय रघुवंशमिति नाम दत्तवान्। रघोः पूर्वमपि यथा दिलीपप्रभृति राजानां वर्णनं सः कृतवान् अस्ति यद्यपि। अतः दिलीपवंशमिति नाम अकृत्वा रघुवंशमिति नामकरणे को हेतुः इति चेत् तत्र रघोः पराक्रमम् अधिकतया वर्णयति। तदुपोद्बलकत्वेन तत्पूर्वराजानामपि वर्णनं करोति। यतोहि तत्पूर्वराजाः अपि तथैव पराक्रमवन्तः। स एव पराक्रमः अग्रे तस्मिन् इतोपि वर्धितः वृद्धः इति आशयम् अथवा वर्णनम् इच्छन् सः रघुवंशमिति नाम दत्तवान्। रघोः वंशम् अधिकृत्य कृतम् इदं काव्यम् इति रघुवंशम् इति नपुंसके अस्ति। अन्यथा वंशः इति पुल्लिङ्गे, रघुवंशः इति सामान्यावसरे, काव्यावसरे रघुवंशम् इति उच्यते काव्यमिति कृत्वा। तावदेव। अद्य एतावदेव वयं विरमामः। एवं रूपेण अद्य रघुवंशस्य राज्ञां सामान्य परिचय गुणान् वर्णयित्वा अस्य ग्रन्थस्य पठने अधिकारी कः सन्तः इति उक्त्वा अनन्तरं प्रतिपाद्यं विषयम् आरभते। वैवस्वतो मनुर्नाम इत्यारभ्य तत्रापि पुनः विशिष्य दिलीपस्य वर्णनं सः इच्छति। अतः तत्र क्षीरनिधाविव इन्दुः क्षीरनिधाविव इत्यारभ्य दिलीपस्य वर्णनं करोति अग्रे।
किमपि प्रष्टव्यम्? Mahodaya, I have a doubt. I have a doubt. Did Kalidasa base Raghuvamsha on Valmiki Ramayana? Somewhere I have heard Vasishtha, while specifying Rama, when Bharata came and spoke to him and wanted Rama to return to Ayodhya, he spoke about Rama's dynasty. There he mentions Agnivarna, Sudarshana Agnivarna, and here in Raghuvamsha, Agnivarna's depiction comes later, isn't it? After Rama. How can Vasishtha tell about Agnivarna to Rama as an ancestor? Or do we have any other source? रघुवंशस्य अग्निवर्णस्य वर्णनमस्ति अस्मिन् काव्ये अन्ते अस्ति। अग्निवर्णमपि वर्णयति, तत्र दुर्गुणाः सन्ति इति कृत्वा वस्तुतः अस्य वंशस्य तत्रैव परिसमाप्तिः जाता इति। नाम अग्रेपि तस्य पुत्रः अपि आसीत्, परन्तु सः सर्वमपि वंशं नाशितवान् अग्निवर्णः तस्य दुर्व्यवहारेण। अतः तत्रैव, यतोहि रामस्य अवतारः कियत्पर्यन्तम् आसीत्, रामस्य अवतारः कुतः जातः? धर्मसंस्थापनार्थम् अवतारः जातः। सर्वेषां रक्षसां नाम रावणस्य संहारः कृतः। अनन्तरं तयोः नाम सीतारामयोः पुत्रौ तावपि अवतारपुरुषौ तावपि देशस्य राष्ट्रस्य रक्षणं कृतवन्तौ। पुनः कुशस्यापि पुत्राणां वर्णनम् अत्र क्रियते, लवस्य पुत्राणां वर्णनं न क्रियते, अत्र कुशस्य अग्रे वर्णनं क्रियते। विशिष्य रामावतारपर्यन्तमेव रामायणम् इत्यस्य विशिष्य अस्माभिः व्यवहारे स्वीक्रियते। परन्तु अग्रेपि राज्ञाम् अस्ति, तत्र अग्निवर्णः इति अन्ते नाम अनन्तरं बहु राजानाम् अनन्तरम् आयाति। रामस्य साक्षात् किमपि नास्ति। अनन्तरं कुशः, कुशस्य पुनः अग्रे 13 वा किमपि सन्तानं भवति। अग्रे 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 अन्ते अस्मिन् काव्ये अग्निवर्णस्य सः वर्णनं करोति। तत्रैव रघुवंशस्य यः प्रभावः आसीत्, रघुवंशस्य नाम सूर्यवंशस्य परिचायक वंशः इति उत्तमत्वम् आसीत्, तद् नष्टम्। अतः तावत्पर्यन्तं वर्णनं कृत्वा सः त्यजति। रघुवंशस्य हननं तेन कृतम् इति। सोऽपि अंशः अस्ति, अन्ते अस्ति, अन्तिमसर्गे। But in Ramayana, Vasishtha mentions about Sudarshana and Agnivarna to Rama as ancestors, not as descendants. That was my question. कुत्र अस्ति तत्? When Bharata comes to the Rama's ashrama, कुत्र अस्ति श्लोकः, कुत्र अस्ति तथा प्रमाणं किम्? I will send it to you. Definitely. That's why I had the doubt where the source of Raghuvamsha is. Dhanyavadः. Okay. Valmiki Ramayana अस्ति वा? Yes, in Valmiki Ramayana. Okay. When Jabali also says to Rama to go back to Ayodhya, afterwards Rama gets upset. He doesn't want to go back to Ayodhya. At that time, Vasishtha tries to pacify him, saying that he is from such a great dynasty and he has his duties as the first son of the dynasty.
So he went while saying that, narrating that, he does, as far as Raghuvamsha is concerned, Aja is the Raghu's son, but there Raghu Aja comes much later. So I had that doubt, from which dynasty lineage we should consider as Rama's ancestors. तत्र कश्चन मतभेदः अस्ति. इदानीं वंशक्रमे तत्र विद्यमानः अन्यः तत्र विद्यमानः अन्यः इति उच्यते. तद् वंशक्रमे किञ्चित् परिवर्तनं दृश्यते रघुवंशे, परन्तु अन्यः इति कुत्रचित् मया श्रुतम्. पश्यामः, एकवारं श्लोकं प्रेषयतु. नमस्ते आचार्य. महोदय, तत्र मतप्रत्यये शुद्धिमत्तरः अस्ति किल महोदय, तत्र तद्वृत्तिः तद् अप्लैस् टु आल् किल. यदा बुद्धिमान् अस्ति, अतीव बुद्धिमान्, बुद्धिमत्तरः, एवं धनवान् तादृशमपि तत्र धनवत्तरः इति वक्तुं शक्यते. Yes, definitely use. अस्तु अस्तु, धन्यवादः. षट् सन्ति, षड्रसाः. षष्ठ्यां कलासु षड्रसाः सन्ति. अन्ये लुप्ताः, कुत्र गताः ज्ञायते. अस्तु, मिलामः अग्रिमसप्ताहे. महोदय, कति श्लोकाः सन्ति अस्मिन् सर्गे? 95. इदानीं कक्षाद्वये 12 जाताः. एकस्यां कक्षायां 15 श्लोकाः भवन्ति चेत् झटिति भवति. अतः इतोपि अग्रे किञ्चित् वेगेन गन्तव्यं. कदाचित् वेगः इदानीमेव वर्ध्यते चेत् अवगमनं न भवेत् इति हेतोः किञ्चित् किञ्चित् मन्दं 6 श्लोकान् वदन्नस्मि. किञ्चित् अग्रिम पर्याये इतोपि श्लोकः पठनीयः. महोदय, गतवर्गे सायन महोदयेन उक्तं यत् परीक्षाः अग्रिमे मासे भविष्यन्ति इति. न, अग्रिममासे न भवन्ति. एकवर्षमस्ति खलु डिप्लोमा. ओके. सत्यम्. अत्र कः संशयः? शङ्कणस्य तु पुत्रो अभूत् शूरः श्रीमान् सुदर्शनः. सुदर्शनस्य अग्रिवर्णः, अग्रिवर्षस्य शीघ्रकः. ओके. Yeah, this is told by Vasishtha to Rama, and in Raghuvamsha we hear all these names after Rama. But how can Vasishtha? Yeah. He's mentioning. एषा पङ्क्तिः कुत्र अस्ति? रामस्य रामं प्रति कथयति इत्यत्र कुत्र अस्ति? तत्र किञ्चित् सन्दर्भः आवश्यकः. तदेव यथा भगिनी उक्तवती, सः वसिष्ठ तथा अयोध्याकाण्डे आगच्छति. सन्दर्भमपि विस्मृतवान् तत्र. Sandarbha, when Sandarbha is when Bharata comes to meet Rama and request him to return to Ayodhya. Everyone tries to convince Rama in Ayodhya Kanda, and even Jabali gives his opinion. When after Jabali speaks, Rama gets upset with Jabali. He is very angry. So to pacify him,
Vasishtha gives the narration about the great Vamsha in which Rama is born, and as the first son of Surya Vamsha, what are his duties, what he can do. While saying that, he gives Raghu's son as somebody else, not as Aja. Aja comes much later. Okay. Nahusha is there. Nabha. Satyam, Satyam. Yeah. So the question is, in Raghu Vamsha, Raghu's son is Aja, and all the other names, Sudarshana and Agnivarna, come much later. Correct. After Kusha's son and everything. There are 21 kings after Kusha, something like that, where they end the narration. Yes, But yes. here the question is, if which lineage we should take. We always say Raghu's son is Aja, Aja's son is Dasharatha, Dasharatha's son is Rama. But in Valmiki Ramayana, in Ayodhya Kanda, what we know, we have seen like this. So the question is, how to analyze this and what to accept. Pashyami sandarbham. 102 chapter 25 shloka. Yes, in 100 around that 100 to 103 sloka of Ayodhya Kanda. Ayodhya Kanda. Okay. एकवारं पश्यामि अहमपि सन्दर्भं दृष्ट्वा वदिष्यामि अग्रिम कक्षायां. तत्र क्रमः भिन्नः वर्णितः अस्ति अत्र रघुवंशे. अस्ति समाधानं. वंशक्रमे परिवर्तनमस्ति. वदिष्यामि अग्रिमकक्षायाम्. अस्तु. समापयामः महोदय. धन्यवादः. धन्यवादः महोदय. धन्यवादः. धन्यवादः महोदय.